इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। भारत यूके इत्येतौ देशौ ऐतिहासिके मुक्तव्यापार समन्वये हस्ताक्षरं कृतवन्तौ। प्रधानमन्त्रिणा नरेन्द्रमोदिना कथितं यत् समन्वयमिदम् उभयराष्ट्रयोः संयुक्त समृद्धेः मार्गं प्रशस्तं करोतीति। विभिन्नेषु विषयेषु विपक्षस्य कोलाहलानन्तरं संसदः उभयसदने सम्पूर्णदिवसाय स्थगिते। षडुत्तर-2000तमवर्षस्य मुम्बई रेल विस्फोट प्रकरणस्य 12 अभियुक्तानां दोषमुक्ततेति प्रकरणे बॉम्बे उच्च न्यायालयस्य आदेशः सर्वोच्च न्यायालयेन स्थगितः। चीनदेशस्य सीमायाम् अमूरप्रदेशे 49 जनैः सह रशियादेशस्य यात्रिविमानं पतितम्। अपि च क्रिकेट क्रीडायां भारतं मैनचेस्टर नगरे चतुर्थनिकषक्रीडायाः द्वितीये दिने 6 क्रीडकानां हानौ 21,300 धावनाङ्कान् व्यरचयत्। अथ वार्ताः विस्तरेण। भारत ब्रिटेन देशौ अद्य ऐतिहासिक पदक्षेपम् अनुसरन्तौ स्वतन्त्र व्यापार सन्धौ हस्ताक्षरं कृतवन्तौ। चेकर्स इत्यत्र स्वकीयेन ब्रिटिश समकक्षीयेण कीर स्टार्मर इत्यनेन सह वार्ताहर संवादे प्रदत्ते वक्तव्ये प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् अद्य भारत ब्रिटेन देशयोः द्विपाक्षिक सम्बन्धानाम् ऐतिहासिकः दिवसः अस्ति। सः प्रसन्नतां प्रकटितवान् यत् अनेकवर्षाणां परिश्रमानन्तरं द्वयोः राष्ट्रयोः मध्ये समग्र आर्थिक व्यापार सन्धिः अभवदिति। सः अवोचत् यत् एषा सन्धिः भारत ब्रिटेन देशयोः संयुक्त समृद्धेः मार्गं प्रशस्तं करोति। सः प्रोक्तवान् यत् भारतीय वस्त्राणि, पादत्राणानि, रत्न आभूषणानि, समुद्रजातानि खाद्यानि, अभियान्त्रिक वस्तूनि च ब्रिटेन देशे उत्तम विपणन अवसरान् प्राप्स्यन्ति। सः अकथयत् यत् इयं सन्धिः भारतस्य यूनां कृषकाणां, मत्स्यपालकानां, MSME इति क्षेत्राणां कृते च विशिष्टरूपेण लाभप्रदा भविष्यतीति। एक और भारतीय टेक्सटाइल, फुटवियर, जेम्स एंड ज्वेलरी, सी फूड और इंजीनियरिंग गुड्स को यूके में बेहतर मार्केट एक्सेस मिलेगा। भारत के एग्रीकल्चर प्रोड्यूस और प्रोसेस्ड फूड इंडस्ट्री के लिए यूके की मार्केट में नए अवसर बनेंगे। भारत के युवाओं, किसानों, मछुआरों और MSME सेक्टर के लिए यह समझौता विशेष रूप से लाभकारी सिद्ध होगा। वहीं दूसरी ओर भारत के लोगों और इंडस्ट्री के लिए यूके में बने प्रोडक्ट्स जैसे मेडिकल डिवाइसेस और एरोस्पेस पार्ट्स सुलभ और किफायती दरों पर उपलब्ध हो सकेंगे। स्वकीये वक्तव्ये ब्रिटेन देशस्य प्रधानमन्त्री कीर स्टार्मरः इत्येषः अवदत् यत् मुक्तव्यापार सन्धिः बृहत्तमा आर्थिकदृष्ट्या च महत्वपूर्णा अस्ति। सः प्रधानमन्त्रिणे मोदिने तस्य नेतृत्वस्य व्यावहारिकतायाः च कृते धन्यवादं प्रायच्छत्। This is the biggest and most economically significant trade deal that the UK has made since leaving the EU. And it's one of the most comprehensive deals that India has ever done. So thank you, Prime Minister, for your leadership and for your pragmatism. Today we're announcing nearly £6 billion in investment and export wins between India and the United Kingdom, creating over 2,200 jobs for British workers. विभिन्न विषयान् अधिकृत्य विपक्षिदलानां विरोध प्रदर्शनानन्तरं संसदः द्वयोरेव सदनयोः कार्याचरणम् एकस्मै दिवसाय स्थगितं सञ्जातम्। लोकसभा सर्वप्रथमम् अपराह्नं 2 यावत् स्थगिता। अन्ततः भोजनस्यानन्तरम् एषा सम्पूर्णदिवसाय स्थगिता जाता। यद्यपि राज्यसभया कानिचित् सूचिबद्ध कार्याणि सम्पादितानि, परञ्च विपक्षस्य विरोधकारणेन सदनस्य कार्याचरणं तत्रापि बाधितम् अभवत्, येन सदनं प्रथमं 2 यावत् अनन्तरं च सम्पूर्णदिवसाय स्थगिता। राज्यसभायाः मनोनीत सदस्येन उज्ज्वल देवराव निकम इत्यनेन अद्य सदनस्य सदस्यत्वेन शपथवचनं स्वीकृतं। विशिष्टरूपेण आकाशवाण्या सह संवादं कुर्वता श्री निकमवर्येण प्रोक्तं यत् सः संसदि निजकर्तव्यानां प्रभावात्मकरूपेण निर्वहनं करिष्यतीति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
सर्वोच्च न्यायालयेन बॉम्बे उच्च न्यायालयस्य आदेशः स्थगितः यस्मिन् 2006 वर्षे मुम्बई रेल विस्फोटक प्रकरणे अभियुक्तभूताः सर्वे 12 जनाः दोषमुक्ताः कृताः आसन्। निर्णयस्यास्य विरोधं कुर्वन् महाराष्ट्र सर्वकार पक्षतः उपस्थितः भारतस्य सॉलिसिटर जनरल तुषार मेहता इत्येषः न्यायमूर्तिनः MM सुन्दरेशस्य न्यायमूर्तिनः NK सिंहस्य च पीठं प्रति अवदत् यत् सः निर्णयानन्तरं कारागारात् मुक्तान् अभियुक्तान् समर्पणार्थं निर्देशं दातुम् आदेशं न याचते इति। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रोक्तवान् यत् भारतस्य जलपोतस्थानकानि यान्त्रिकीकरणस्य व्यापार सुगमतायाः च माध्यमेन वैश्विक वाणिज्यिक केन्द्रत्वेन विकसितानि भवन्ति। श्रीमोदिना एतद् वक्तव्यं जलमार्गमन्त्रिणा सर्वानन्द सोनोवालवर्येण एकस्मै दैनिक वार्तापत्राय लिखितं लेखं प्रकाशयता कथितम्। वार्तापत्रे एषा वार्ता प्रकाशिता आसीत् यत् कथं जलपोत निर्मातृ संस्थानानि भारतीय निर्मातृभिः सह सहकार्यं कुर्वन्ति सन्ति। अनेन सहकार्येण अधिकाधिकानाम् आजीविकानां निवेशानां च मार्गाणि प्रशस्तानि भवन्ति। स्वकीय लेखे सः प्रोक्तवान् यत् क्षमता विस्तारेण यान्त्रिकीकरणेन च सुगम व्यापारे ध्यानं केन्द्रितं कुर्वत् भारतं विशाखापत्तनं मुन्द्रा JNPA कामराजर सदृशानां जलपोतस्थात्राणां वैश्विक मानकम् उन्नतशिखरं प्रति अनयत्। मन्त्रिणा समुद्रक्षेत्रे स्थिरतायै पर्यटनावसराय आर्थिक विस्ताराय च भारतस्य प्रतिबद्धता अपि प्रकाशिता। 49 जनान् वहत् रशिया देशस्य यात्रिक विमानं गुरुवासरे पूर्व अमूर प्रदेशस्य टिंडा नगरं निकषा पतितम्। टास इति श्रोतानुसारं न्यून दृश्यतायाम् अवतरणकाले चालकदलस्य त्रुटिः सम्भाव्य कारणं मन्यते इति। अंगारा एयरलाइन्स इति संस्थया सञ्चालितं ऑन्टोनोव AN-24 इति विमानं स्वस्थानात् प्रायशः 10 मीलमिते दूरे एव राडार इत्यतः अपागच्छत्। पश्चात् रक्षकाः दूरस्थे वने जाज्वल्यमानानि भग्नावशेषाणि अपश्यन्। प्रवर्तन निदेशालयः अद्य रिलायंस अनिल अंबानी समूहोद्योगं विरुध्य ऋणपूर्तौ अनियमिततया सह धनशोधन विषयं चाभिलक्ष्य 35 स्थलेषु आकस्मिकान्वेषणाय अगच्छत्। अन्वेषणे निरीक्षणीयाः 50 उद्योगविशेषाः 25तः अधिकाश्च जनाः सन्ति। प्रवर्तन निदेशालयः अवदत् यत् प्रारम्भिकान्वेषणे 17-द्विसहस्रतम वर्षतः 19-द्विसहस्रतम वर्षान्तं यावत् नैजिक वित्तकोषेभ्यः प्रायः 300 कोटि रूप्यकाणां ऋणस्य विचलनं प्रकटितमस्तीति। भारतीय ऋतुविज्ञान विभागेन अद्य तटीय कर्नाटक ओडिशा प्रदेशयोः अत्यधिकतोऽधिकवर्षा भविष्यतीति पूर्वानुमानं कृतमस्ति। अद्य मध्य महाराष्ट्रे छत्तीसगढ़े पश्चिमबंगस्य गांगीय क्षेत्रे मध्यप्रदेशेन सह दक्षिण द्वीपकल्पीय भारते चापि प्रचण्डतोऽधिकवृष्टिः भविष्यतीति ऋतुविज्ञान विभागेन पूर्वानुमानं कृतमस्ति। श्वस्तनं यावत् पूर्वोत्तर भारते बिहार पूर्व उत्तर प्रदेश झारखंड उत्तराखंड इत्येतेषु प्रदेशेष्वपि प्रचण्ड वृष्टेः संभावना वर्तते। अन्ते क्रीडावार्तासु बैडमिंटन क्रीडायां भारतस्य शीर्ष पुरुष युगलः सात्विक साईराज रंकी रेड्डी चिराग शेट्टी चेतौ अद्य चाइनादेशस्य चांगझौ नगरे चाइना ओपन सुपर 1000 इति प्रतियोगितायाः प्रागुपान्त्यचक्रं प्रविष्टवन्तौ। क्रिकेट क्रीडायां भारतं मैनचेस्टर नगरे चतुर्थ निकषक्रीडायाः द्वितीये दिने इंग्लैंड देशं विरुध्य प्रथमपार्यां भोजनावकाशं यावत् 6 क्रीडकानां हानौ 21,300 धावनाङ्कान् व्यरचयत्। अन्ते मुख्यवार्ताः पुनरेकवारम्। भारत यूके इत्येतौ देशौ ऐतिहासिके मुक्तव्यापार समन्वये हस्ताक्षरं कृतवन्तौ। विभिन्नेषु विषयेषु विपक्षस्य कोलाहलानन्तरं संसदः उभयसदने सम्पूर्णदिवसाय स्थगिते। षडुत्तर-द्विसहस्रतम वर्षस्य मुम्बई रेल विस्फोट प्रकरणस्य 12 अभियुक्तानां दोषमुक्तेति प्रकरणे बॉम्बे उच्च न्यायालयस्य आदेशः सर्वोच्च न्यायालयेन स्थगितः। चीनदेशस्य सीमायाम् अमूर प्रदेशे 49 जनैः सह रशिया देशस्य यात्रिविमानं पतितम्। अपि च क्रिकेट क्रीडायां भारतं मैनचेस्टर नगरे चतुर्थ निकषक्रीडायाः द्वितीये दिने 6 क्रीडकानां हानौ 21,300 धावनाङ्कान् व्यरचयत्। इति वार्ताः।